ाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने नामिकाभ्यां नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः सर्वगत्वात्मने करतलकरपुष्टाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै भूषट् निरूढपश्वन्दात्मने कवचाय हुं ज्योतिष्टोमात्मने नेत्रत्रयाय ऊषडो सर्वकृत्वात्मने अस्त्राय पटों भूर्भुवस्त्वः रोमिति दिग्बन्धः ध्यानं मा पातालतपस्थलान्तपूर्णब्रह्माण्डमाविस्फुर ज्योतिष्पाणिकलिङ्गमौलिबलस्फूर्णेन्दुवान्तामृतैः हस्तोकामृतवेकवारमंशो रुद्राणुवाकाञ्च ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोमुञ्चेक्ष्मु ब्रह्माण्डव्याप्तदेहवसितैमुरया वाशमानाभुजङ्गैः कण्ठे कालाः कवरताकलाशशिकलास्तण्डकोदण्डहस्ताः द्रक्ष्या रुद्राक्षभूषातुललिता विभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटिता विभवाण प्रयच्छन्तु सौख्यं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायं शुद्धं पूर्णचिदानन्दं सदाशिवमहं भजे। च मे मयश्च मे प्रियञ्च मे नवामश्च मे कामश्च मे सौवंश्च मे पुत्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्तानुता च मे क्षेमश्च मे दुश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे. అందరు పట్టుకోండి ఇట్లా. జ్ఞా.